केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। या सृष्टिस्रष्टुराद्या वहति विधिहुतं याः वीर्या च होत्री ये द्वे कालं विधत्त श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीजप्रकृतिरित्येया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनभिरवतवस्ताभिरष्टाभिरीशः शकुन्तला न किञ्चिदुक्त्वा प्रस्थितैव। अनसूया हासार्थं परिहासार्थं सखी नयुक्तम् अकृतसत्कारम् अतिथिविशेषं विसृज्य स्वच्छन्दतो गमनम् इति उक्तवती। स्वेच्छया भवती न गच्छेत् अतिथेः अस्य पुरोवर्तिनः पुरुषस्य सत्कारम् अकृत्वा भवती न गच्छेत् इत्युक्तवती। किन्तु तद्वाक्यं श्रुत्वापि शकुन्तला न किमपि उक्त्वा प्रस्थिता, गन्तुमुद्युक्ता। तदा राजा ग्रहीतुमिच्छन् निगृह्य आत्मानं गन्तुम् उद्युक्तां प्रस्थितां शकुन्तलां ग्रहीतुं शकुन्तलाया सह मनः सम्पृक्तमस्ति राज्ञः। अत एव कारणात् शकुन्तला यदा प्रस्थिता तदा एषः अपि तया आकृष्टः। तस्मात् राजा ग्रहीतुमिच्छन् आत्मानं निगृह्य इति पुनः आत्मानं निगृह्य आत्मगतं मनसि स्वगतं वदति, अहो चेष्टाप्रतिरूपिका कामिजनमनोवृत्तिः चेष्टानुरूपिका अस्ति, चेष्टानुरूपा अस्ति कामिजनमनोवृत्तिः। यथा चेष्टा प्रवृत्ता तद्वत् मनोभावः अपि मम। चेष्टा शकुन्तलां ग्रहीतुम् उद्युक्ता अस्ति, तर्हि तच्चेष्टा अनुरूपा अस्ति मनोवृत्तिः अपि, मनः अपि शकुन्तलाम् इच्छति इति। चेष्टानुरूपा कामिजन मनोवृत्तिः, कामिजनानां ये स्निह्यन्ति, ये कामयन्ते, इच्छन्ति, तेषां कामिजनानां किमिच्छन्ति? स्त्रियं। कामिजनानां तेषां मनोवृत्तिः अपि चेष्टानुरूपा भवति इति। इदं वाक्यम् इम्पार्टेण्ट्। अहं हि अनुयास्यन् मुनितनयां सहसा विनयेन वारितप्रसरः स्थानात् अनुच्चलन्नपि गत्वेव पुनः प्रतिनिवृत्तः। अनुयास्यन् मुनितनयां सहसा विनयेन वारितप्रसरः स्थानात् अनुच्चलन् अपि गत्वा इव पुनः प्रतिनिवृत्तः। अहम् उपरि अस्ति अहमिति। मुनितनयाम् अनुयास्यन् सहसा विनयेन वारितप्रसरः स्थानात् अनुच्चलन्नपि गत्वा इव पुनः प्रतिनिवृत्तः। मुनितनयाम् अनुयास्यन्, मुनितनया मुनेः तनया पुत्री शकुन्तला प्रस्थिता अस्ति। प्रस्थितां मुनितनयां शकुन्तलाम् अनुयास्यन्, अनुगमिष्यन्। एषः अपि शरीरेण किञ्चित् गन्तुमुद्युक्तः इव। अतः अहं मुनितनयाम् अनुसरिष्यन्, अनुयास्यन्, अनुगमिष्यन् सहसा हठात् झटिति सपद्येव विनयेन वारितप्रसरः। विनयवशात् इत्युक्ते विवेकवशात् वारितप्रसरः। वारितः प्रसरः येन सह,
वारितः प्रसरः नाम शरीरगमनं चेष्टा चेष्टां वारितवान् गमनं वारितवान् इति गन्तुमुद्युक्तः तथापि वारितगमनः अहं विवेकवशात् अहं तादृशः अहं स्थानात् अनुच्चलन्नपि स्थानात् यत्र स्थितवान् तस्मात् स्थानात् अनुच्चलन्नपि ईषच्चलनम् अकुर्वन् ईषदपि चलनम् अकुर्वन्नपि गत्वा इव पुनः प्रतिनिवृत्तः गत्वा पुनः प्रतिनिवृत्तः इव शकुन्तलाम् अथवा शकुन्तलायाः समीपं गत्वा पुनरागतः इव इति किं वदति यदा शकुन्तला प्रस्थिता तदा दुष्यन्तः अपि मनसा प्रस्थितः शरीरेण तत्रैव स्थितः शरीरेण तिष्ठन्नपि अहं मनसा तावत्पर्यन्तं शरीरेण तिष्ठन्नपि गत्वा आगतः इव उत्प्रेक्षां करोति न गतवान् किन्तु गत्वा आगतः इव इत्युक्ते मनसा तु गतवान् पुनः विवेकेन सह ओहो इति आत्मानमेव निगृह्य स्थितवान् नियन्त्र्य स्थितवान् ततः कथयति स्थानाद् अनुच्चलन्नपि ईषदपि स्थानात् च्युतः न जातः स्खलितः अथवा कम्पितः न जातः तथापि गत्वा शकुन्तलायाः समीपं गत्वा आगतवानिव अभूवम् अहम् इति श्लोकस्यास्य अर्थः अत्र आर्याच्छन्दः अनुयास्यन् अनु उपसर्गपूर्वक या प्रापणे धातोः किमस्ति शत्रुप्रत्ययान्तं रूपं लृटस्सद्वा इति सूत्रेण शत्रुप्रत्ययः विहितः लृटस्सद्वा इति अनुयान् इति भवति अनुगच्छन् अनुयान् लटि लृटि अपि शत्रु विधीयते अनुयास्यन् यास्यति इति दृट् ततः शत्रु प्रत्यये अनुयास्यन् इति भवति अनुगमिष्यन् तद्वत् मुनितनया मुनेः तनया मुनितनया तां सहसा वेगेन विनयेन वारितप्रसरः विनयः इत्युक्ते इन्द्रियाणां जयं प्राह विनयं मुनिसत्तमः वरतो मुनिः इति तत्र विनयः इत्यस्य प्रकृते स्थाने अर्थः कः इत्युक्ते इन्द्रियाणां जयः इन्द्रियनिग्रहः इति तात्पर्यम् इन्द्रियाणां जयः एव विनयः अत्र प्रकृतस्थले सः प्रणयति राजा प्रणयति शकुन्तलां तथापि अत्र विनयेन तिष्ठति इत्युक्ते इन्द्रियं न गृह्य तिष्ठति इत्यभिप्रायेण विनयशब्दः अत्र प्रयुक्तः वारितप्रसरः वारितः प्रसरः प्रसरः इत्युक्ते गमनं येन सह वारितप्रसरः स्थानात् अनुच्चलन्नपि चलधातुः अत्र शत्रुप्रत्ययः अनुपसर्गपूर्वक अनु उत् एवं खलु स्थानात् अनुच्चलन्नपि न उच्चलन् अनुच्चलन् न उच्चलन् अनुच्चलन् उच्चलन् इत्यत्र उत् उपसर्गः चलधातुः शत्रुप्रत्ययः गत्वा इव गत्वा इव गत्वा इव इत्यत्र उत्प्रेक्षालङ्कारः संभावना ऊहा क्रियते न गतवान् किन्तु गत्वा इव इति संबोधनं पुनः प्रतिनिवृत्तः शकुन्तलां निरुध्य प्रियं वद हल न ते युक्तं गन्तुं न गन्तव्यं प्रियं वद सम्यक् गृह्णाति इदानीं शकुन्तला न गन्तुं शक्यते
किमर्थं सभ्रूभङ्गं पृच्छति किं निमित्तम् अरे अहं गच्छामि किमर्थं माम् अवरुणधि भवति सभ्रूभङ्गं किमर्थं किं निमित्तं केन कारणेन अहं गन्तुं न शक्नोमि प्रियमदा कथयति वृक्षसेचने द्वे धारयसि मे ये हि तावत् आत्मानं मोचयित्वा ततो गमिष्यसि द्वे वृक्षसेचने धारयसि वृक्षसेचने द्वे मे द्वे वृक्षसेचने धारयसि वृक्षसेचनं वेदे खलु वृक्षद्वयस्य सेचनं भवत्याः निमित्तं मया पूर्वं कृतम् आसीत् सेचनद्वयं तत् त्वया इदानीं प्रतिकर्तव्यं तदा साम्यं भवति मदीयं कार्यं त्वया कर्तव्यम् अवशिष्टमस्ति द्वे वृक्षसेचने धारयसि इति प्रयोगः संस्कृते अद्दम् अद्दं किमुच्यते अद्दं न धनं स्वीक्रियते खलु लोन् स्वीक्रियते खलु तत् लोन् स्वीक्रियते चेत् भवता मया लोन् स्वीकृतं तदा भवान् किं वदति 100 रूप्यकाणि अहं स्वीकृतवान् दिनद्वयानन्तरं भवान् किं वदति 100 रूप्यकाणि भवता मह्यं दातव्यमस्ति भवता स्वीकृतं दातव्यमस्ति इति वदति खलु तथा प्रियं वदा शकुन्तलायाः सेचनकार्यं कृतवती 10 वृक्षाणां शकुन्तलायाः कार्यं 10 वृक्षाणाम् अनसूयायाः तस्य लतानां प्रियमदायाः इति विभागं कृत्वा कार्यं क्रियमाणं वर्तते तत्र श्रान्ततावशात् कारणान्तरवशात् शकुन्तलायाः सेचनकार्यं प्रियमदया कृतमस्ति तत्र सेचन वृक्षद्वयस्य सेचनं प्रतिकर्तव्यमस्ति अवशिष्टं कृतवती शकुन्तला वृक्षद्वयस्य इतोपि कर्तव्यमस्ति तत् स्मारयति तथा कथं गच्छसि तत् वृक्षद्वयस्य सेचनं कृत्वा आत्मानं ऋणात् मोचयित्वा आत्मानं मोचयित्वा ततो गमिष्यसि येहि आगच्छ इति अवोचत् प्रियमदा इति बलादेनां निवर्तयति बलात् निवर्तयति शकुन्तला राजा भद्रे वृक्षसेचनादेव परिश्रान्ताम् अत्र भवतीं लक्षये तथा हि अस्याः प्रियमदां कथयति राजा भद्रे कल्याणी वृक्षसेचनादेव परिश्रान्ताम् अत्र भवतीं लक्षये वृक्षसेचनकार्यादेव अत्यन्तं श्रान्ता शकुन्तला इति अहं भावयामि तस्याः दर्शनेन भवती पुनः तदेव वदति वृक्षसेचनकार्यमेव अवशिष्टं मदीयं भवती कृत्वा आत्मानं मोचयित्वा गच्छतु इति कथयति कथम् अत्यन्तं परिश्रान्ता वर्तते शकुन्तला वृक्षसेचनात् ओहो परिश्रान्तता जाता वा भवता आम् परिश्रान्तता ज्ञाता कथम् स्रस्तां सावतिमात्रलोहिततलो बाहू घटोत्क्षेपणात् अद्यापि स्तनवे पथुं जनयति श्वासः प्रमाणाधिकः स्रस्तं कर्णशिरीशरोधिवदने घर्माम्भसां जालकं बन्धे स्रंसिनि चैकहस्तयमिताः पर्याकुला मूर्धजाः पश्य कथं श्रान्ता वर्तते शकुन्तला स्रस्तां सौ अतिमात्रलोहिततलौ बाहू घटोत्क्षेपणात् अद्य अपि स्तनवे पथुं जनयति श्वासः प्रमाणाधिकः स्रस्तं कर्णशिरीशरोधि वदने घर्माम्भसां जालकं बन्धे स्रंसिनि च एकहस्तयमिताः पर्याकुलाः
मूर्धजा। घटोत्क्षेपणात् अतिमात्र लोहिततलो बाहु अंसौ स्रस्तौ। अद्यापि प्रमाणाधिकः श्वासः स्तनवेपथुं जनयति। वदने कर्णशीर्षरोधी घर्माम्भसां जालकं स्रस्तं। स्रंसिनी बंधे एकहस्तयमिताः मूर्धजाः पर्याकुलाः अथवा पर्याकुलाः मूर्धजाः। अनेके अंशाः अस्याः शकुन्तलायाः शरीरगताः शरीरे स्थिताः परिवर्तिताः दृश्यन्ते श्रान्तिकारणात्। के तथा परिवर्तिताः अंशाः इति चेत् घटोत्क्षेपणात् घटस्य कलशस्य उत्क्षेपणात् उन्नयनात् असकृत जलकुंभस्य उन्नयनात् लोहिततलौ बाहु घटस्य कलशस्य बहुवारम् एवं जलकुंभस्य उन्नयनात् लोहिततलौ बाहु बाहोः बाहुद्वयस्यापि वर्णः लोहितः रक्तः जातः। किंच अंसौ स्रस्तौ अंसौ भुजौ स्रस्तौ पतितौ इत्यर्थः। भुजौ एवं स्टिफ् एवं न वर्तेते। भुजौ बहुवारं कलश जलकुंभोत्थानात् जलकुंभोत्थापनात् अंस्रौ स्रस्तौ पतितौ वर्तेते। अद्यापि प्रमाणाधिकः श्वासः स्तनवेपथुं जनयति। प्रमाणाधिकः श्वासः श्वासोच्छ्वास प्रमाणं किंचित् निर्धारितमस्ति सामान्यजनस्य। अधिक कार्यवशात् श्रान्ततावशात् तत् प्रमाणात् अधिक श्वासोच्छ्वासः संभवति। प्रकृतं शकुन्तलायाः प्रमाणाधिकः श्वासः वर्तते। असकृत एवं असकृत प्रमाणाधिक श्वासोच्छ्वास कारणात् स्तनवेपथुं जनयति। अयं श्वासः अधिकः प्रमाणाधिकः श्वासः स्तनवेपथुं स्तनयोः कंपनं जनयति। अद्यापि जनयति इत्युक्ते अधिकरूपेण जनयति इत्यर्थः। अधिकतया अपेक्षा स्वाभाविकतया कश्चन स्तनवेपथुः जायते एव। प्रकृतकार्यकरण श्रान्ततावशात् तदपेक्षया अधिकतया स्तनकंपं जनयति श्वासः। पुनः वदने कर्णशिरीशरोधी घर्माम्बसां जालकं। मुखे श्रान्ततावशात् घर्मकणिकाः स्वेदकणिकानां जालकं समूहः वर्तते मुखे। स्वेदकणिकाः कदा भवन्ति? श्रान्तता कारणात् घर्माधिक्येन भवति, अन्यथा श्रान्ततायाः आधिक्यात् भवति। अत्र श्रान्ततां सूचयति तत् घर्माम्भसां जालकं। घर्मः नाम आतपः, औष्ण्यम्, अम्भः नाम जलमित्यर्थः। आतप वशात् जायमान जलानां जालकं कणिका। तत् कर्णशिरीषविरोधी अस्ति। कर्णयोः अलङ्कारार्थं धृतं यत् शिरीषं पुष्पमस्ति कोमलं, तत् शिरीषपुष्पं पुष्पस्य नाशनशीलमस्ति। तस्य कोमलतायाः पुष्पस्य कोमलतायाः नाशनशीलमस्ति। तत् जालकं स्वेदकणिका इत्युक्ते
कर्णा मुखे पूर्णतया कर्णपर्यन्तं वदने स्वेदकणिका वर्तते इत्यभिप्रायः। मुखं पूर्णतया स्वेदकणिकया आवृतमस्ति इति तृतीयो हेतुः श्रान्ततायाः। बन्धे स्रंसिनि जैकहस्तनियताः पर्याकुला मूर्धजाः। किञ्च स्रंसिनि बन्धे एकहस्त यमिताः पर्याकुलाः मूर्धजाः। मूर्धजाः केशाः, मूर्धनि जायन्ते इति मूर्धजाः, केशाः इत्यर्थः। केशाः पर्याकुलाः व्यत्यस्ताः जाताः। कथं सन्ति? स्रंसिनि बन्धे, स्रंसिनि शिथिले, शिथिले बन्धे एकहस्तनियताः, एकेन हस्तेन नियन्त्रिताः। तर्हि शिथिले बन्धे एकेन हस्तेन नियन्त्रिताः केशपाशाः सन्ति इति चतुर्थो हेतुः शकुन्तलायाः श्रान्ततापादकः, श्रान्ततासूचकः। सम्यक् स्मर्तव्यम्। अग्रिमकक्षायां पृच्छते चेत् वक्तव्यं शकुन्तला कथं श्रान्ता इति निरूपयति राजा इति चेत् स्वस्तांसावतिमात्रलोहिततलौ इत्यादिना श्लोकेन चत्वारः हेतवः अत्र निर्दिष्टाः। तस्याः शकुन्तलायाः श्रान्ततापादकाः, श्रान्ततासूचकाः इमे हेतवः सन्ति। अतः प्लीस् मास्तु। किमर्थं शकुन्तलायाः गमनम् अवरुणति प्रियं वदे, तस्याः अवरोधः, गमनस्य अवरोधः मास्तु, सा गच्छतु इति चिन्तयन् राजा किं करोति? तदहमेव येनाम नृणां करोमि। तस्मात् कारणात् शकुन्तला श्रान्ता इति कारणात् अहमेव येनां शकुन्तलाम् अनृणां ऋणमुक्तां करोमि, ऋणान्मुक्तां करोमि। ऋणमस्ति खलु वृक्षसेचनद्वयं, तर्हि तस्याः ऋणम् अहमेव मोचयामि। किं भवान् वृक्षसेचनं करोति वा? ऋणमोचनं कर्तव्यं चेत् मया धनं दातव्यं भवते। तृतीयः वदति मास्तु भो, किमर्थं तं भवान् भर्सयति, तर्जयति, कियद्धनम् अहं दास्यामि इति ददाति खलु। तद्वत् शकुन्तला श्रान्ता अस्ति, मास्तु भो तस्ताम् अहं ऋणमुक्तां करोमि इति दुष्यन्तः वदति इत्युक्ते किं सः सेचनं करोति वा? किं करोति पश्यामः। किं करोति? इत्यङ्गुलीयं दातुमिच्छति, अङ्गुलीयं दातुमिच्छति, अङ्गुलीयकं रिङ्ग्, अङ्गुलीयकं दातुमिच्छति। उभे नाम मुद्राक्षराण्यनुवाच परस्परम् अवलोकयतः। उभेऽपि अनसूया प्रेमदा च नाममुद्राणि अवलोक्य, अङ्गुलीयके लिखितं नामाक्षराणि अवलोक्य परस्परम् अवलोकयतः। दुष्यन्तः इति लिखितमस्ति अङ्गुलीयके, तद्दृष्ट्वा तत् पश्यतः। तदा राजा कथयति, तयोः विस्मयः जातः। तदङ्गुलीयकं दुष्यन्तः इति राज्ञः नाम अक्षरयुतम् अङ्गुलीयकं दृष्ट्वा विस्मयो जातः। अतः राजा तद् ज्ञात्वा कथयति, अलम् अस्मान् अन्यथा सम्भाव्य, अस्मान् नाम मामिति, माम् अन्यथा सम्भाव्य राजा दुष्यन्तः एव एषः इति, यतोहि तथा न सम्भावयन्तु, अहं राजा दुष्यन्तः इति न चिन्तयन्तु। राज्ञः परिग्रहः अयं, राज्ञः परिग्रहः नाम राज्ञः सकाशात् परिग्रहः अयं। राजा दत्तवान्, मया परिगृहीतमित्यर्थः। राज्ञा दत्तं, मया परिगृहीतम्, अतः राज्ञः परिग्रहः अयम् इति राजपुरुषं माम् अवगच्छ
मां राजपुरुषम् अवगच्छ अवगच्छथ द्विवचनम् अवगच्छत बहुवचनं तर्हि तीसरा सति मां राजपुरुषम् अवगच्छथ राज्ञः पुरुषः अहं राज्ञा इदं दत्तमस्ति अङ्गुलीयकम् इति उक्तवान् प्रियं वद तेन हि नार्हति एतदङ्गुलीयकम् अङ्गुलीवियोगम् आर्यस्य वचनेन अनृणा इदानीम् एषा तेन हि तेन कारणेन राज्ञः दुष्यन्तस्य अङ्गुलीयकमिदम् अथवा दुष्यन्तेन दत्तम् अङ्गुलीयकमिदं तर्हि इदम् अङ्गुलीवियोगं नार्हति राज्ञा दुष्यन्तेन दत्तम् अङ्गुलीयकं खलु तर्हि अङ्गुलीवियोगं नार्हति तव अङ्गुल्यामेव एतद् भवेत् इत्यर्थः अन्येन दत्तं खलु प्रीत्या केनचित् कारणेन दत्तं चेत् भवान् ददाति वा भो मम प्रेयसी दत्तवती भो इति वदति अहं न ददामि इति वदति खलु मम माता दत्तवती अहं न ददामि मम पिता दत्तवान् इति वदति खलु न ददाति अपेक्षते चेत् अन्यदेव अहं क्रीत्वा दास्यामि इदं तु न ददामि तथा तत्र कश्चन भावात्मकः सम्बन्धः भवति तदर्थं प्रियं वद कथयति तेन हि अङ्गुलीवियोगम् इदम् अङ्गुलीयकं नार्हति भवतः अङ्गुल्यामेव भवतु अङ्गुलीयकं तर्हि ऋणमोचनम् अरे आर्यस्य वचनेन अनृणा इदानीम् एषा आर्यस्य भवतः वचनेनैव कथनेनैव एषा अनृणा जाता ऋणमुक्ता जाता तत्र किमस्ति भो भवान् एतावत् उक्तवान् खलु अहम् एनां ऋणात् मोचयामि पर्याप्तम् अङ्गुलीयकं दातव्यम् इति नास्ति अङ्गुलीयकं भवतः अङ्गुल्यामेव शोभते हला शकुन्तले मोचितासि अनुकम्पिना आर्येण अनुकम्पिना दयावता आर्येण अनेन पुरुषेण त्वं मोचिता असि अथवा महाराजेन इत्युक्ते महाराजभावः कथं स तु दुष्यन्तः आत्मानं महाराजः इति न परिचाययति तस्य वदन शरीरगाम्भीर्यादि सम्भाषण गाम्भीर्यादि परिशीलनेन राजा इति अवगम्यते चेदपि सः आत्मानं राजानं राजा इति न परिजायते तर्हि अत्र महाराजेन इति कथम् अनेन अनुकम्पिना राजपुरुषेण भवती मोचिता वर्तते इत्युक्तवती अथवा महाराजेन इति वदति किमर्थं महाराजेन इति किमर्थं राजभावः अस्मिन् अस्ति इति वा यतोहि तं पुरुषं राजाय प्रेषितवान् एवं सम्यक् राजपुरुषः खलु राजपुरुषः अपि सामान्यप्रजानां कृते राजतुल्यः एव भवति राजपुरुषः राजवद् व्यवह्रियते अतः महाराजेन यतोहि महाराजस्य अनुग्रहपात्रम् इति तु ज्ञायते तद् अङ्गुलीयकदर्शनेन
महाराजः अयं नास्ति इति पक्षे, महाराजः एषः न इति पक्षेपि, राजपुरुषः इति पक्षेपि अङ्गुलीयकम् अस्ति, अङ्गुलीयकं राज्ञा दत्तम् इत्युक्ते तस्य अनुग्रहपात्रम् इति विशेषः खलु। तेन तादृश राजानुग्रहभाग् एषः इत्यतः राज्ञा प्रेषितः अयमपि असामान्यः इति धिया राजानुग्रहः एव अत्र जातः, अतः महाराजेनैव मोचिता त्वम् इति पक्षान्तरम् उक्तवती। गच्छ इदानीं, तर्हि इदानीं गच्छ, प्रियं वद उक्तवती शकुन्तला आत्मगतं। यद्यात्मनः प्रभविष्यामि प्रकाशं का त्वं विसर्जितव्यस्य रोद्धव्यस्य वा। यद्यात्मनः प्रभविष्यामि, अरे अहं गन्तुं प्रभविष्यामि, गन्तुं प्रभुः, भवत्या वक्तव्यमिति अस्ति वा, भवत्याः अनुमतिः स्वीकरणीया वा। अतः का त्वं विसर्जितव्यस्य रोद्धव्यस्य वा, विसर्जितव्यस्य रोद्धव्यस्य वा इत्यस्य का अर्थः। गच्छ इति अनुमतिं दातुम् अथवा मा गच्छ इति गमनं निषेद्धुं त्वं का। मम इच्छा गच्छामि उत न वा गच्छामि इति शकुन्तला उक्तवती। प्रियं वदाम। राजा शकुन्तलां विलोक्य आत्मगतं किन्नु खलु यथा वयम् अस्याम् एवम् इयमपि अस्मान् प्रति स्यात्। किन्नु खलु यथा वयम् अस्याम् एवम् इयमपि अस्मान् प्रति स्यात्। तस्य तर्कः किन्नु खलु यथा वयमस्याम् एवम् इयमपि अस्मान् प्रति स्यात्। अथवा लब्धावकाशा मे प्रार्थना कुतः। तर्कः तस्य कः तर्कः। यथा वयमस्याम्, अहं यथा एतस्यां चिन्तयामि, एतस्याः विषये अथवा एतस्याः विषये चिन्तयामि, किं तथैव माम् एषापि चिन्तयति। कन्फ्यूषन् अस्ति। किन्नु खलु यथा वयम् अस्याम् एवम् इयम् अस्मान् प्रति स्यात्। अथवा इति प्रतिषेधः। कस्य प्रतिषेधः। संशयस्य पूर्वं कृतस्य तर्कस्य प्रतिषेधः। आक्षेपालङ्कारः। आक्षेपस्वयं तस्य प्रतिषेधो विचारणात्। प्रथमं यथा अहं येनां चिन्तयामि तथा येषा मां चिन्तयति किम् इति तर्कः। अनन्तरं तर्कस्य निषेधः, प्रतिषेधः। अथवा इत्यनेन। अथवा इत्युक्ते तर्कः मास्तु इत्युक्ते एषः तथा चिन्तयति इत्याशयः। मामपि चिन्तयति। तत्र किं प्रमाणं। कुतः। वाचं न मिश्रयति यद्यपि मद्वचोभिः कर्णं ददात्यभिमुखं मयि भाषमाणे कामं न तिष्ठति मदाननसम्मुखीना भूयिष्ठमन्यविषया न तु दृष्टिरस्याः। एते तत्र हेतवः। एषा शकुन्तला अपि मां तथैव चिन्तयति यथाहं ताम् इत्यत्र। किं तत्। वाचं न मिश्रयति यद्यपि मद्वचोभिः कर्णं ददाति अभिमुखं मयि भाषमाणे कामं न तिष्ठति मदाननसम्मुखीनां भूयिष्ठम् अन्यविषया न तु दृष्टिः अस्याः। कथमन्वयः।
वाचं यद्यपि मध्वचोभिः वाचं न मिश्रयति तथापि मयि भाषमाणे कर्णम् अभिमुखं ददाति। यद्यपि मदाननसम्मुखीना कामं न तिष्ठति तथापि अस्याः दृष्टिः भूयिष्ठम् अन्यविषया न। पुनः यद्यपि मध्वचोभिः वाचं न मिश्रयति तथापि मयि भाषमाणे अभिमुखं कर्णं ददाति। मदाननसम्मुखीना कामं न तिष्ठति किन्तु अस्याः दृष्टिः भूयिष्ठम् अन्यविषया न। कः अर्थः? यद्यपि मध्वचोभिः यद्यपि वस्तुतः मध्वचोभिः मम भाषणेन सह वाचं न मिश्रयति। वाचं वाक्यं न मिश्रयति इत्युक्ते मिश्रसम्पर्के वाचः सम्पर्कं न करोति, मया सह संवादं न करोति इत्यर्थः। अहं भाषे चेत् तस्य भाषणस्य उत्तरमिव तस्य भाषणस्य समाधानमिव संवादं न करोति। यद्यपि मध्वचोभिः वाचं न मिश्रयति न योजयति, मम वचोभिः सह वाचं न योजयति, तथापि मयि भाषमाणे सति यदा अहं भाषे तदा अभिमुखं कर्णं ददाति। अहं किं वदामि इति श्रोतुकामा अभिमुखं कर्णं ददाति। कर्णं ददाति इत्युक्ते कान देती है माने कर्णं ददाति इत्युक्ते शुश्रूषति इत्यर्थः। शुश्रूषते इत्यर्थः। कर्णं ददाति इत्युक्ते तर्हि मयि भाषमाणे सति अभिमुखं ममाभिमुखं कर्णं ददाति। एषः किं वदति इति श्रोतुकामा। पुनः मदाननसम्मुखीन कामं न तिष्ठति। मम आननसम्मुखीन मुखस्य पुरतः कामं न तिष्ठति, निश्चयेन न तिष्ठति। मम मुखस्य पुरतः साक्षात् न तिष्ठति। किन्तु अस्याः दृष्टिः भूयिष्ठम् अन्यविषया न। अस्याः दृष्टिस्तु मम पुरतः न विद्यते चेदपि तस्याः दृष्टिः भूयिष्ठम् अन्यविषया न वर्तते। तस्याः दृष्टिस्तु अत्रैव निहिता वर्तते, अन्यत्र निहिता न वर्तते। इत्युक्ते किम्? अत्रैव निहिता वर्तते। कुत्र? मयि इति अंशद्वयेन किं निश्चितं? सा अपि मामेव चिन्तयति। यदि मां न चिन्तयति तर्हि एवं किमर्थं? तस्याः सर्वदा दृष्टिः अत्र अहं किं वदामि इति श्रवण इच्छा कुतः? अतः किं निर्णीयते? सा अपि मां चिन्तयति। एतावत् विचारे जायमाने सति नेपथ्ये भो तपस्विनः सन्निहितास्तपोवन सत्वरक्षायै भवता प्रत्यासन्नः किल मृगया विहारी पार्थिवो दुष्यन्तः इति वचनं श्रूयते। अस्तु, अद्य एतावता विरमामः। सुकृति जनहृति परिलसित शुभ
भारत भुवि परिलसित काव्य मनोज्ञ भाषा